ராம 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 ராம. ஸ்ரீமத் வால்மீகி ராமாயணம் சுந்தரகாண்ட பாராயணம் 68th Sargam. Here the Hanuman is giving the hope to goddess Sita Devi. All are requested to pray for yourself and your family to have a good health and wealth. अष्टषष्ठितमः सीता समाश्वासनघतनम् अदाहमुद्धरं देव्या पुनरुग्धः शशंप्रमः दवस्नेहान् नरव्याघ्र सौहार्दादानुमञ्जवैः एवं बहुविधं वाष्यो रामो दाशरथिस्त्वयाः यदा मामानुभ्याशीक्रं हद्वा रावणमाहवे यति वा मन्यसे वीरवसैकाहमरिन्दमः कस्मिंश्चित् संवृते देशे विश्रान्तः शोकमिष्यसि मम साभ्यल्प भाग्यायाः सान्निध्याद्धव वानर अस्य शोकविभागस्य मुहूर्तं स्याद्विमोक्षणम् गते हि द्वयि विक्रान्ते पुनरागमनाय वैः प्राणानमभिसान्ध्योः मम स्यान्नात्र संशयः दवादर्शनजः शोको भूयो मां परितापयेत् दुर्गान्धः पराभूता दुर्गतां दुःखभागिनीम् अयं च वीरा सन्देह सृष्टस्देवममाक्रदः सुमहां स्वद् सहायेषु हर्यषु हेषु हरीश्वरः गतं नु गलु दुष्पारं दरिष्यन्ति महोदतिं तानि हर्युषः सैन्यानि धौवा नरवरात्मजौ त्रयाणमेव भूतानां सागरस्यास्वलङ्घने शक्तिः स्याद्वैनदेयस्य वायोर्वा दववानग तदस्मिन् कार्यनिर्योगे वीरैवं दुरतिक्रमे किं पश्यसि समादानां द्वं हि कार्यविताम्बरः काममश्यध्वमेवैक कार्यस्य परिसाधने पर्याब्धः परवीरज्ञ यशस्यस्ते बलोदय फलैः समग्रैर्यदि मां हद्वा रावणमाहवे विजयी स्वां पुरीं रामो नयेद्दस्याद्यशस्करम् यदा अहं तस्य वीरस्य वनातुमतिना हृता रक्षसा तद्भयादेव तथा नार्हति राघवः पवैस्तु सङ्कुलां कृत्वा लङ्कां परमलार्धनः मां नयेद्यदि काकुत्स्थलस्य सदृशं भवेत् तत्यदादस्य विभ्रान्तमनुरूपं महात्मनः भवद्याः वशूरस्य तथा ध्वमववादय ततर्बोहितं वाक्यं प्रश्रितं हेतुसंहितं निशम्याहं तदः शेषं वाक्यमुद्धरमब्रवम् देवि हर्युषः सैन्यानमीश्वरः प्लवताम्बरः शुक्रीवः सन्द्वसम्पन्नस्दवार्धे कृतनिश्चयः दश्य विक्रमसम्पन्ना सद्वतन्तो महाबलाः मनःसलकल्पसम्पाता निदेशहरये स्थिताः येषां नोबरीनाथस्तान् न धीर्यक् सज्जते गतिः न शक्कर्मसु सीतन्ति महत्स्वमिततेजसः असकृद्धैर्महाभागैर्वानरैर्बलदर्भितैः प्रदक्षिणीकृता भूमिर्वायुमार्गानुसारिभिः मद्विशिष्टा च तुल्या च सन्ति तत्र वनौकशः मत्तप्रत्यवरकचिन्
नास्ति सुग्रीवसन्निधौ अहं दावदिवः प्राब्धो किं पुनस्ते महाबलाः न हि प्रकृष्टा प्रेष्यन्ते हीदरे जनाः ततवं परितापेन देवि मन्युर्वैधुविते येघोद्भातेन वै लङ्कामेष्यन्ति हरियूतबाः मम पृष्ठगदौ दौ च चन्द्रसूर्याविदोदितौ द्वत्सकाशं महापागे नृसिंहावाकामिष्यतः अरिग्नं सिंहसङ्कासं शिभ्रं त्रश्यति राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपस्थितं न कत्तं श्रायुतान् वीरान् सिंहचार्दूलविक्रमान् वानरान् वारणेन्द्राभान् क्षिप्रं त्रश्यसि सङ्कतान् शैलाम्बुदनिगशानां लङ्कामलयसानुषः नर्ददां कविमुग्यानं शिरात् श्रोयसी स्वनं निवृद्धवनवासं च द्वयाहार्दमरिद्दमम् अभिषिक्तमयोध्यायां क्षिप्रं दृश्यसि राघवं ततो मया वाक्प्रधीनभाषिणा शिवा पृष्ठाभिरावि प्रसादिता झकामचान्दिं मम मैथिलात्मजा धवाने शोकेन तथा अभिपीडिता इति श्रीमद् रामायणे सुन्दरकाण्डे अष्टषष्टितम सर्गः श्रीसुन्दरकाण्डः सम्पूर्णः राम राम जय राजा राम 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 जय सीताराम राम राम जय राजा राम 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 जय सीताराम राम राम जय राजा राम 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 जय सीताराम जय बोल रामचंद्र मूर्ति की जय आंजनेय स्वामी की जय. Thus in this Srimad Valmiki Ramayanam, so far this is Sundarakanda Parayanam. All the 68 sargams are chanted. Here, though it is the Sundarakanda Parayanam Sampurnaha stated, that the next is chanting is Sri Rama Pattabhisheka. Here all are requested to hear this chanting also. Jai Anjaneya Swami ki Jai.